ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते श्रौत्रार्हन्ति च निरून्यैर्महर्षिभिर्हृदिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयते नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र वैदिकी प्रक्रिया इत्याख्यं प्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र प्रथमः पाठः गतपाठः प्रवृत्तः। अस्मिन् प्रथमे पाठे सर्वादौ अस्माभिः इतः अग्रे नाम एतत् प्रकरणादारभ्य अग्रे च कः व्याख्याता भवति तस्य व्याख्यातुः परिचयः कृतः। तदीयानि मङ्गलत्वेन रचितानि पद्यानि अपि अस्माभिः पठितानि। जयकृष्ण नाम अयं व्याख्याता रघुनाथमहोदयस्य तृतीयः पुत्रः इति तत्र पद्येषु एतेन उक्तं। ततः किमर्थं वैदिकप्रक्रिया अथवा वैदिकम् इदं प्रकरणम् अपेक्षितम् अस्यापि नाम तत्र प्रतिपादनम् अपेक्षितम् अथवा वैदिकानां शब्दानामपि अन्वाख्यानम् अपेक्षितम् इति एतं विषयमादायापि अस्माभिः तत्र चर्चा कृता। ततः तत्र अग्रे अस्माभिः तत्र पाठारम्भात् पूर्वं विशिष्टाः नाम सूत्रारम्भात् पूर्वं विशिष्टाः केचन सिद्धान्ताः भाष्यप्रामाण्यपूर्वकतया नाम वैदिकानामपि शब्दानाम् अन्वाख्यानं पार्थक्येन अपेक्षितं। लौकिकाः यद्यपि वेदेपि प्रयुज्यमानाः भवन्ति तथापि वैदिकाः विशेषेण पार्थक्यं भजन्ते शब्दाः इति पठितं। तत्र च प्रथमं सूत्रं छन्दसि पुनर्वसोरेकवचनम् इति पठितं। तत्र द्वयोः एकवचनं वा स्यात् इति सूत्रस्य अर्थः दृष्टः। पुनर्वसु नक्षत्रं पुनर्वसु वा इति उदाहरणं च तत्र दृष्टं। लोके तु द्विवचनमेव पुनर्वसु इत्येव इति भवति इति च तत्र उक्तं। ततः परं विशाखयोश्च इति सूत्रं पठितं। तत्र द्वयोः एकवचनं विकल्पेन भवति अतः प्राग्वत् इति तत्र उक्तं। विशाखानक्षत्रं विशाखे वा इति तत्र उदाहरणत्वेन दृष्टं। ततः चतुर्थपादस्थम् अग्रिमं सूत्रं पठितं। षष्ठीयुक्तश्छन्दसि वा इति। षष्ठ्यन्तेन युक्तः पतिशब्दः छन्दसि घिसंज्ञो वा स्यात्। घिसंज्ञकः विकल्पेन भवति इति तत्र पठितम्। अतः घिसंज्ञापक्षे नाभावः नाम न इति आदेशः आङ्गोना स्त्रियाम् इत्यनेन भवति इति कृत्वा क्षेत्रस्य पतिना वयम् इति वैदिकम् उदाहरणं दृष्टं। ततः उक्तम् इह वेति योगं विभज्य छन्दसि इत्यनुवर्तते। सर्वे विधयश्छन्दसि वैकल्पिकाः सर्वे विधयः छन्दसि विकल्पेन प्रवर्तन्ते इति च तत्र सिद्धान्तः आविष्क्रियते। ततः उक्तं तेन बहुलं छन्दसि इत्यादिः अस्यैव प्रपञ्चः इत्युक्तं। तदनन्तरं तत्र यचिभम् इति भसंज्ञां स्मारितवान्। ततः निमित्तेषु असत्स्वपि नाम निमित्तानि न भवन्ति चेदपि केषाञ्चन शब्दानां भसंज्ञा अपेक्षिता वत् प्रत्यये परतः इति तदर्थं वार्तिकम् अस्माभिः पठितं। नभोङ्गिरो मनुषां वच्युपसङ्ख्यानम् इति। तत्र नभसा तुल्यं नभस्वत् इति उदाहरणं दृष्टं।
तत्र उक्तं भत्वाद् ऋत्वा भावः, नाम ऋत्वं न भवति इति भत्वस्य फलं भवति। अतः ऋत्वाय पदत्वमपेक्षितं, पदत्वं च भत्वेन बाध्यते इति कृत्वा ऋत्वा भावः भवति, सकारः तथैव तिष्ठति, नभस्वत् इति भवति। अङ्गिरसशब्दस्य तु अङ्गिरस्वत् अङ्गिरः इति उदाहरणं पठितम्। मनुष्यशब्दस्य मनुष्वदग्ने इति पठितं। प्रकृते षत्वमेव भवति, तत्र ऋत्वं तु न भवति। भत्वात् आदेशप्रत्ययोः इत्यनेन सकारस्य षत्वं भवति। पदसंज्ञा यदि स्यात् तदा तु ऋत्वमेव स्यात्, षत्वं न स्यात्। अतः पदसंज्ञायाः प्रकृते भसंज्ञया बाधः अस्माभिः कृतः दृष्टः इति विशेषः दृष्टः। ततः तत्र एतावान् विषयः मूले पठितः। तत्र यद्यपि मनुष्य इति शब्दमादाय तस्य सिद्धेः विषये वक्ष्यते, नाम मनुष्य इति शब्दः कथं सिद्धः भवति तद् वयम् अग्रिमे पाठे पठिष्यामः अचिरेण अधुनैव। गतपाठस्य अन्ते व्याख्यापङ्क्तयः इत्थम् आसन्, ताः सकृत् पठामः, पठित्वा अग्रे गच्छामः। नभस्वदिति तेन तुल्यम् इति वतिः भत्वफलमाह मनुष्वदग् नैव ऋत्वाभाव इति ससजुषोरुः इति प्राप्तस्य तत्र हि पदस्य इत्यनुवर्तते। अंगिरसा तुल्यमंगिरसवत् अत्रापि देहली दीपकन्यायेन ऋत्वाभाव इति सम्बध्यते। मनुष्यवदिति मनुषा तुल्यम् अत्र भत्वात् आदेशप्रत्ययोः इति शः पदसंज्ञायां तु ऋत्वं स्यात् न षत्वम् अपदान्तस्येति वचनात् इति एतावत् पर्यन्तं व्याख्याभागं च वयं गते पाठे पठितवन्तः। अयम् अस्माकं क्रमे प्रथमः पाठः तत्र वैदिकीप्रक्रियायाः वर्तते, तस्याः प्रक्रियायाः प्रवृत्तः अभूत् इति। तत्र एतावान् विशेषः सम्पन्नः। अधुना अस्माकं क्रमे द्वितीयः पाठः अस्याः वैदिकप्रक्रियायाः आरब्धः भवति। तत्र अग्रे पठामः। व्याख्याता इंगितं करोति बाहुलकादिति मूले द्रष्टव्यं। तत्र उक्तं जने रुसिः इति विहितः उसि प्रत्ययः मनेरपि बाहुलकात् एवं खलु। अस्माभिः इदं सूत्रं नाम जने रुसिः इति उणादिसूत्रं यद् वर्तते तत्सूत्रम् उणादिप्रकरणे उणादिप्रपञ्चने विस्तरेण पठितम्। अतः तत्र प्रयोगः वस्तुतः अस्माभिः साधितः कः इति चेत् जनुः इति जन्मार्थे सः प्रयोगः साध्यते। परन्तु उणादयो बहुलम् इति उक्तमेव अस्ति। तस्य बहुलग्रहणस्य प्रयोजनविषये यद्यपि चर्चाः अस्माभिः तदा तदा कृताः एव, परन्तु तत्र नाम विशेषेण अत्रापि तस्य फलं बहुलग्रहणस्य फलं चर्च्यमानं वर्तते। तत् किं नाम मनेरपि बाहुलकात् इति पश्यन्तु। यद्यपि सूत्रे तत्र मनधातोः ग्रहणं न कृतं वर्तते, परन्तु उणादयो बहुलम् इत्येतेषां विषये नाम उणादीनां विषये बहुलग्रहणं स्वयं सूत्रकारेणैव कृतं वर्तते इति कृत्वा मनधातोरपि उस् प्रत्ययस्य मनुस् इति
शब्दः तत्र सिद्धः भवति। अतः आदेशप्रत्ययोः इत्यनेन सूत्रेण तत्र षत्वमुच्यते मनुष् इति भवति। मनुष्वद् इत्यत्र तु विशेषेण तत्र षत्वम् उक्तमेव, यतः भसंज्ञायाः बाधः क्षन्तव्यः पदसंज्ञायाः बाधः तत्र यदा जातः तदा एव अत्र षत्वमपि प्रवृत्तम्। अन्यथा सस्य तत्र ऋत्वं भवति स्म पदसंज्ञायां सत्यान्तु इति तत्र अस्माभिः दृष्टम्। सम्यक्। अग्रे किं कथयति पश्यामः। व्याख्याता च किं कथयति अत्र बाहुलकादिति बहून् अर्थान् लाति इति बहुलं ला आदाने तस्मात् आतोनुपसर्गे इति कः किमपि नास्ति। बहुलशब्दस्य रूपसिद्धिं कथयति। बहुलस्य भावः बाहुलकं मूले उक्तं खलु बाहुलकात्। तर्हि बाहुलकशब्दस्य अर्थः कः नाम बहुलस्य भावः बाहुलकं भवति। कुतः कथयति मनोज्ञादित्वाद् वुञ् मनोज्ञादिगणे पठितत्वात् प्रकृते वुञ् इति प्रत्ययः भवति। सम्यक् इत्यस्ति। इदानीम् अग्रे प्रकृते एकं सूत्रं दृश्यते, तत् पठनीयं वर्तते। सूत्रं नास्ति, तत् वार्तिकम् अस्ति, क्षन्तव्यः। वृष्वण्वस्वश्वयोः तत्र मूले वार्तिकत्वेन निर्देशः मम पुस्तके न दृश्यते, परन्तु पुस्तकान्तरं यदि पश्यामः तर्हि वार्तिकत्वेन अस्य ससङ्ख्यं निर्देशः दृश्यते। भवतु तर्हि वृष्वण्वस्वश्वयोः इति वर्तते वार्तिकम्। अस्य वार्तिकस्य अर्थः ज्ञेयः वर्तते। ततः अपि पूर्वम् अत्र कति पदानि सन्ति इत्यपि द्रष्टव्यम्। तत्र प्रायः पदानां परिचयार्थं सकृत् अस्माभिः एकवारम् अर्थः द्रष्टव्यः। वृषणीत्येतद्वसु वृषण पश्यन्तु, व्याख्यातारं पश्यन्तु। वृषण इति एतत् वसु अश्व एतयोश्च वृषण इति एतद् वसु अश्व एतयोः च परतः भत्वं स्यात्। वृषण वस्वश्वयोः, तर्हि वृषण इति प्रथमाविभक्तेः एकवचनान्तं भवति। वस्वश्वयोः इति सप्तम्यन्तं भवति इति किञ्चित् सूत्रार्थपठनेन पदच्छेदपरिचयः अत्र प्राप्तः। यद्यपि तथा न भवति, पदच्छेदाः तु आदौ एव स्पष्टीकर्तव्यः भवति, परन्तु कदाचित् पदच्छेदकरणे सन्देहः भवति, तदा अर्थं वा पठित्वा वयं पदस्य निर्णयम् अथवा पदच्छेदम् इदमित्थन्तया ज्ञातुं नूनं शक्नुमः। तर्हि वृषण इति शब्दस्य भसंज्ञा भवति कदा? यदा वसु इति शब्दः अथवा अश्व इति शब्दः परतः भवति तदा। व्याख्याता कथयति निपातनान्येतानि छन्दोविषयाणि इति कैयटः। छन्दोविषयाणि इमानि निपातनानि भवन्ति इति कैयटः कथयति। एवं खलु वृषण्वसुरिति। तत्र किं कथयति लोके वृषवसुः वृषाश्वः इति भवति इति भावः। एवं खलु। तर्हि रूपं किं साधनीयं वर्तते तदेव व्याख्यात्रा यत्र इङ्गितं कृतं। किं वृषण्वसुरिति मूले पश्यामश्चेत् तत्र वृषण् वर्षुकं वसु यस्य सः वृषण्वसुः नाम वर्षुक इति शब्दः वृषण इति शब्दस्य अर्थत्वेन उक्तः मूले। वृषण् वसु यस्य सः वृषण्वसुः।
तर्हि प्रकृते वृषन् इत्येतस्य वसु इति शब्दे परतः भत्वं प्रकृतवार्तिकेन जातं, भत्वं जातम् इति कृत्वा तस्य पदत्वं न तिष्ठति। कस्य? वृषन् इति शब्दस्य पदत्वं न भवति इति कृत्वा न लोपः प्रातिपदिकान्तस्य इत्येतस्य प्रवृत्तिरपि न भवति। यतः न लोपः प्रातिपदिकान्तस्य इत्यनेन सूत्रेण यदि न लोपः विधेयः तर्हि तत्र तन्नाम पदसंज्ञापि अपेक्षिता भवति तस्य नान्तस्य प्रातिपदिकस्य, प्रातिपदिकसंज्ञापि अपेक्षिता भवति। अत्र तु प्रातिपदिकसंज्ञा अस्ति चेत् न लोपः कर्तुं नैव शक्यते, पदसंज्ञापि अपेक्षिता भवति इति कृत्वा पदसंज्ञायाः प्रकृते बाधः एव क्रियते इति कृत्वा पदसंज्ञायाः बाधात् न लोपः प्रातिपदिकान्तस्य इत्यस्य वृत्तिर्न भवति, नकारः तथैव तिष्ठति न वा? तद् अग्रे वक्ष्यति, मूले स्वयं वक्ष्यति खलु। नकारः तथैव स्थितश्चेत् तर्हि प्रकृतिरणत्वं भवति। अट्कुवाङ्मम् इत्यनेन णत्वे सति वृषन् वसुः इति रूपं सिद्धं भवति। इति तु वसुशब्दे परतः। एवमेव अश्वशब्दे परतः अपि एवं भत्वं वृषन् शब्दस्य उच्यते। कथयति? वृषा अश्वो यस्य, वृषा अश्वः यस्य असौ वृषणश्वः। कः? वृषणश्वः इति भवति। प्रकृते वृषण अश्व इत्यवस्थायां तत्र वृषण इति शब्दस्य भत्वं भवति, पदत्वस्य बाधः भवति। अतः अत्रापि नकारः न लुप्यते। व्याख्याता कथयति न लोपः प्राप्त इति। ततः पूर्वं व्याख्याता उक्तवान् एव लोके वृषवसुः वृषाश्वः इत्येव भवति, नाम तत्र नकारलोपः भवत्येव इति भावः। वेदे एव एषा व्यवस्था। सम्यक् कथयति? इहान्तर्वर्तिनीं विभक्तिमाश्रित्य पदत्वे सति, एवं खलु? नाम इदानीं वसुशब्दे परतः अश्वशब्दे च परतः कश्चन समासः तु आश्रीयते एव खलु। अतः समासः यदि आश्रितः तर्हि पूर्वपदात् अपि सुबुत्पत्तिः भवति खलु। अतः तस्य सुपः लोपे सति अथवा विभक्तिः सुब्रूपा या विभक्तिः वर्तते तस्याः विभक्तेः लोपे सति अन्तर्वर्तित्वेन आश्रयणं कृत्वा प्रत्ययलक्षणम् आश्रित्य पदत्वे सति न लोपः प्राप्तः भत्वात् वार्यते। नाम पदत्वं तदा भवति, पदत्वं भवति चेत् न लोपः प्रातिपदिकान्तस्य इत्यनेन न लोपः प्राप्तः भवति। अतः तस्य न लोपस्य बाधाय प्रकृते किमुच्यते चेत् भत्वम् उच्यते। अतः भत्वकरणसामर्थ्यात् पदत्वमेव न भवति, पदत्वं न भवति चेत् तत्र न लोपस्य प्रवृत्तिरपि न भवति इति व्याख्याता कथयति। न लोपः प्रातिपदिकान्तस्य इत्यनेन अग्रे कथयति अत एवेति। मूले पश्यामः। अत एव पदान्तस्य इति णत्वनिषेधोऽपि न। एवं खलु? इदानीं पदस्य अन्तेऽपि भवति खलु वृषण इति शब्दः। तर्हि पदान्तस्य पदस्य अन्ते विद्यमानस्य नकारस्य णत्वं न भवति। ग्रामान् इत्यादीनां साधनसमये अस्माभिः पठितं खलु। इति चेत् तस्यापि प्रकृतिर्णत्वस्य निषेधः न भवति इति। अल्लोपो नः इत्यल्लोपो न अनङ्गत्वात्। व्याख्याता कथयति अत एवेति भत्वादेव इत्यर्थः अनङ्गत्वात् कथयति। अल्लोपो नः इत्यत्र अङ्गस्य इत्यधिकारात्। एवं खलु? अतः अल्लोपो नः इत्येतस्यापि प्रकृते प्रवृत्तिः न भवति। परन्तु अल्लोपो नः इत्येतस्य प्रवृत्तौ तु भसंज्ञाकारणं न भवति, परन्तु अनङ्गत्वात्। एवं खलु? नाम अल्लोपो नः इत्यत्र अङ्गस्य इत्यधिकारः, तत्र अङ्गस्य इति अनुवर्तते। एवं खलु? तर्हि प्रकृते अस्य अङ्गत्वं न भवति।
खलु? यतः अधुना भत्वे सति पदत्वं नास्ति, पदत्वं नास्ति चेत् अङ्गत्वं वक्तुं न शक्यते। यतः यस्मात् प्रत्ययः विधीयते तस्य खलु अङ्गत्वं भवति। अतः अङ्गत्वमेव नास्ति, तर्हि अल्लोपोऽपि प्रकृते न भवति इति आशयः। सम्यक् इति अहं चिन्तयामि। इति एतावान् विशेषः वृषण्वस्वश्वयोः इति वार्तिकस्थः प्रकृते दृश्यते। अग्रे भवति सूत्रम् अयस्मयादीनि छन्दसि इति। तत्र अयस्मयादीनि इति प्रथमाविभक्तेः बहुवचनान्तं पदं भवति। छन्दसि इति प्रथमान्तं भवति, नैव सप्तम्यन्तं भवति, सप्तमीविभक्तेः एकवचनान्तं भवति। अत्र अयस्मयः आदिः येषान्ते अयस्मयादीनि एवं रीत्या विग्रहः कर्तव्यः। बहुव्रीहिः अत्र समासः भवति। तत्र कथयति एतानि छन्दसि साधूनि इति मूले कथयन्नस्ति। छन्दसि एते यथा दृश्यन्ते, यथा वर्तन्ते, तथा साधुत्वं प्रतिपाद्यते। तत्र अयस्मयादिः कश्चन गणः भवति। तत्र केचन शब्दाः पठ्यन्ते, नाम वैदिकाः शब्दाः एव तत्र भवन्ति। आकृतिगणः सः भवति, तत्र गणस्य निश्चिता काचित् संख्या न भवति। व्याख्याता किं कथयति इति पश्यामः। आनन्तर्यात् भसंज्ञाद्वारेण एव निपातनं प्राप्तम् इत्याह संज्ञाद्वयमपि इति मूले पश्यन्तु। भसंज्ञाधिकारात् यथा योग्यं संज्ञाद्वयं बोध्यम् इति। खलु संज्ञाद्वयमपि भवति। तत्र भसंज्ञा वा पदसंज्ञा वा इति भावः। तत्र भसंज्ञा अथवा पदसंज्ञा नाम अपेक्षा, लक्ष्यानुरोधेन अपेक्षायां सत्यां भसंज्ञा वा वक्तव्या, लक्ष्यानुरोधेनैव अपेक्षायां सत्यां तत्र पदसंज्ञा वा वक्तव्या भवति इति भावः। अग्रे कथयति तथा च वार्तिकम् उभयसंज्ञान्यपि इति वक्तव्यमिति। परन्तु ततः पूर्वं किम् उक्तवान्? संज्ञाद्वयं बोध्यं। तत्र व्याख्याता किञ्चन कथयन्नस्ति। ननु अनन्तरस्य विधिर्वा भवति प्रतिषेधो वा भवति इति न्यायं बाधित्वा उभयसंज्ञाविधाने किं प्रमाणम् इत्यतः अनन्तरस्य विधिर्वा भवति प्रतिषेधो वा भवति इति च अस्माभिः पूर्वं सुष्ठुतया पठितम् अस्ति एव। अतः प्रकृते अनन्तरं नाम समीपस्था अव्यवहिता या संज्ञा वर्तते भसंज्ञा, तस्याः एव प्रवृत्तिः स्यात्। अयस्मयादीनि छन्दसि पदसंज्ञा न स्यात्, तर्हि उभयसंज्ञा विधानं कुतः? नाम संज्ञाद्वयमपि प्रकृते कथं स्यात् इति चेत् तत्र वार्तिकमुच्यते। तथा च वार्तिकमिति उभयसंज्ञान्यपि इति वक्तव्यं। नाम अयस्मयादीनि यानि शब्दस्वरूपाणि वर्तन्ते तानि उभयसंज्ञान्यपि भवन्ति। लक्ष्यानुरोधेन भसंज्ञान्यपि भवन्ति, पदसंज्ञानि अपि भवन्ति। पदसंज्ञाश्रितं यदि कार्यं किञ्चन अपेक्षितं तर्हि पदसंज्ञाग्राह्या, पदसंज्ञाश्रितं कार्यं यदि अपेक्षितं तर्हि पदसंज्ञाग्राह्या भवति इति भावः। सम्यक्। तत्र वार्तिकं पठितम्। इदानीम् उदाह्रिय तत्र उदाहरणं प्रस्तूयते। ससुष्टुभासर्क्वता गणेन इत्यस्ति। अत्र
आम् ऋक्वता इति अस्ति। ऋच् इति शब्दात् मतुप् इति प्रत्ययः भवति। सम्यक्। तत्र मादुपधायाश्च मतोर्वयवादिभ्यः झयः इत्यादि मकारस्य वत्वविधानं पठितं खलु अस्माभिः। मकारस्य वत्वं भवति, वकारः भवति। अतः ऋच् वत् इति भवति। सम्यक्। तत्र उच्यते पदत्वात् कुत्वं। नाम ऋच् इत्यस्य पदत्वं भवति। यद्यपि तत्र मतुप् इति प्रत्यये परतः पदत्वं भवति, परन्तु भत्वमपि यदि अत्र उच्येत तर्हि भत्वात् पदसंज्ञायाः बाधः खलु स्यात्। अतः पदत्वमपि अत्र लक्ष्यानुरोधेन भवति। कुत्वार्थं प्रकृते पदत्वमपि भवत्येव इति भावः। अतः पदत्वात् कुत्वं केन चोः कु इत्यनेन तदेव कथिति व्याख्यातः। चोः कुः इत्यनेन तत्र व्याख्यायां चो एतदनन्तरं विसर्गः न दृश्यते, योजनीयः। चोः कुः इत्यनेन ततः किमुक्तं मूले भत्वात् जष्ट्वाभावः। जष्ट्वाभाव इति कथयति झलाञ्जषोन्ति इति प्राप्तस्य नाम जष्ट्वाभावः अपि अत्र भवति। तच्च भत्वमपि भवति। भत्वसामर्थ्यात् प्रकृते पदत्वं न भवति। पदत्वाभावात् प्रकृते जष्ट्वाभावो प्रकृते जष्ट्वमपि न भवति। जष्ट्वाभावः भवति, नाम जष्ट्वस्य अभावः भवति भावः। सम्यक्। तत्र कथयति मूले जष्ट्वविधानार्थायाः पदसंज्ञायाः भत्वसामर्थ्येन बाधात्। नाम जष्ट्वविधानार्था या पदसंज्ञा भवति, पदसंज्ञा नाम जष्टं कर्तव्यं चेत् पदसंज्ञा अपेक्षिता भवति खलु। अतः पदसंज्ञा एव तत्र न भवति तर्हि कथं वा पदसंज्ञा कथं वा तत्र जष्टं स्यात्। अतः भत्वेन बाधः क्रियते, परन्तु कुत्वे कर्तव्ये तु पदत्वम् अपि भवति। अत एव उक्तं खलु उभयसंज्ञान्यपि। पूर्वं मया उक्तं खलु लक्षानुरोधेन पदसंज्ञा चेत् पदसंज्ञा, भसंज्ञा चेत् भसंज्ञा न। कदाचित् संज्ञाद्वयमपि भवति, नाम उभयसंज्ञा अपि भवति। तर्हि तत्तत्संज्ञाश्रितं प्रयोजनं तत्र साध्यते। सम्यक्। तत्र ऋक्वता इति प्रयोगः खलु साधितः। तं प्रयोगं पश्चात् कथयन् अस्ति एषः कः व्याख्याता। ऋक्वतेति किं कथयति अयस्मयादिषु ऋक्वतेत्यादयः समुदायाः एव बोध्याः। नाम प्रकृतेयोः समुदायभूताः शब्दाः प्रकृते भवन्ति। तेन जष्ट्वम् अस्तु कुत्वं मा भूत् इति वैपरीत्येन प्रसज्येत इति बोध्यम्। जष्ट्वमेव अस्तु, जष्ट्वम् अस्तु कुत्वं मा भूत् इति वैपरीत्येन प्रसज्येत। कः अभिप्रायः व्याख्यातुः? नाम यावत् अहम् अत्र अवगन्तुं यत्नं कुर्वन्नस्मि, समुदायः तर्हि समुदायः नाम प्रकृतिप्रत्ययसमुदायभूताः शब्दाः एव अत्र ग्राह्याः। यदि अत्र स्वातन्त्र्येण पृथक्तया ऋच् इति शब्दः अपि अस्मिन् गणे पठनीयः तर्हि जष्ट्वम् अस्तु कुत्वं मा भूत् एवं खलु। जष्ट्वमेव भवतु, कुत्वस्य प्राप्तिः न भवतु। नाम पदान्तकार्यम् एव भवतु। तर्हि तत्र अन्यस्मिन् शब्दे अपरे सति अथवा निमित्ताभावे सति कुत्वं तु न भवेत् इति विपरीतार्थाः अनपेक्षिताः अर्थाः असिद्धान्तपराः अपि फलिताः स्युः। अतः प्रकृते लक्ष्यानुरोधेन समुदायभूताः शब्दाः नाम प्रकृतिप्रत्ययसमुदायभूताः शब्दाः एव गृह्यन्ते इति व्याख्यातुः अयम् अभिप्रायः इति अवगन्तुं मया यत्नः कृतः। इतोपि परिष्कृत्य अयम् व्याख्यातुः अयम् अभिप्रायः इतोपि परिष्कृत्य गृहीतुं शक्याः
मया च दोषेण तस्य अभिप्रायः गृहीतः स्यात् कृपया मामपि परिष्कुर्वन्तु भवन्तः श्रोतारः इति प्रार्थये। अग्रे कथयति किम्? नैनमिति इति। तत्र मूले उदाहरणमस्ति। किमस्ति चेत् नैनं हिन्वन्त्यपि वाजिनेषु इत्यस्ति। तत्र वाचामिनाः प्रभवः तेष्वपि एनं विद्वांसं न हिन्वति विवदितुं न गच्छन्ति इत्यर्थः। सम्यक् व्याख्यात्रा तत् सरलीकृत्य बोधितमस्ति। वस्तुतः अत्र प्रयोगः वर्तते वाजिनेषु। वैदिकप्रयोगः यः साधनीयः वर्तते सः वाजिनेषु इति भवति। व्याख्यात्रा उक्तं वाचाम् इनाः इति तत्र विग्रहः भवति। इन इति शब्दः अत्र अकारान्तः। वाचाम् इनाः भवन्ति वाजिनाः तेषु वाजिनेषु इति भावः। तर्हि अत्र वाच इन इति स्थितिः भवति। तर्हि वाच इत्येतस्य अधुना पदसंज्ञा अपि भवति भसंज्ञा अपि भवति। पदसंज्ञा फलं मूले कथयति अत्र पदत्वात् जस्त्वं। चकारस्य स्थाने पदत्वात् जकारः जस्त्वं पुरस्कृत्य आगच्छति। वाज इन इति जायते। सम्यक्। ततः भत्वात् कुत्वा भावः इति अग्रे उक्तम्। भत्वं भवति इति कृत्वा कुत्वस्य अभावो भवति। अतः जकारस्य कुत्वं न भवति, अन्यथा तस्य स्थाने गकारः आगच्छति स्म। वागिनेषु इति अनिष्टं रूपं भवति स्म। अपेक्षितं तु यद्रूपं तत् वाजिनेषु इत्येव अस्ति इति भावः। सम्यक् इति अस्ति अत्र विशेषः। सम्यक्। अग्रे चतुर्थे पादे एव अन्याञ्च काञ्चित् व्यवस्थां कथयन्नस्ति। तत्र सूत्रं पूर्वम् अस्माभिः पठितं वर्तते। ते प्राग् धातोः तत् कथयति व्याख्याता। ते प्राग् इति व्याख्यातं न। ते प्राग् धातोः नाम गत्युपसर्गसंज्ञकाः ये भवन्ति ते धातोः पूर्वं प्रयुज्यन्ते इति खलु तेषां विषये अस्माभिः पठितं वर्तते। तच्च अस्माभिः पूर्वं तिङन्तप्रकरणे सुष्ठुतया पठितम्। अस्यापवादमाह। अस्य अपवादं कथयति। छन्दसि इत्यादि नाम सूत्रं वर्तते। छन्दसि परेऽपि इत्यस्ति। मूले अष्टमं सूत्रमिति दृश्यते मम पुस्तके, परन्तु तथा नास्ति। 81तमम् इदं सूत्रं भवति, अतः संख्या परिष्करणीया। भवतु नाम। तर्हि प्रकृते किमुच्यते चेत् छन्दसि परे अपि के ते इत्यस्य अनुवर्तनं भवति अत्र। ते प्राक् धातोः। ते च के गत्युपसर्गसंज्ञाः। तत्र गतिः इत्यस्य उपसर्ग इत्येतस्य च अनुवर्तनं भवति। गतिश्च उपसर्गाः क्रियायोगे गतिश्च एवं खलु। तदेव अग्रे कथयति व्याख्याता। गत्युपसर्गसंज्ञकाः छन्दसि परे प्रयोक्तव्याः। अभिशब्दात् पूर्वे न परे अपि भवन्ति पूर्वे अपि भवन्ति। नाम प्रागपि धातोः प्रागपि प्रयुज्यन्ते परतोपि प्रयुज्यन्ते इति भावः। इत्येकं युगपद उदाहरणम् अग्रे वक्ष्यति। इतोपि अत्र सूत्रं वर्तते। व्यवहिताश्च इत्यपि अस्ति। व्यवहिताः इति प्रथमाविभक्तेः बहुवचनान्तं भवति। च इति अव्ययपदं भवति।
प्रकृतेपि ते प्राग्धातोः इत्यतः ते इत्यनुवर्तते, धातोः इति च अनुवर्तते। छन्दसि परेपि इत्यतः छन्दसि इत्यपि अनुवर्तते। सूत्रार्थः मूले स्पष्टत्वान्नोक्तः व्याख्यात्र उच्यमानः वर्तते। तत्पश्यामः। किं व्यवहिताः अपि गत्युपसर्गसंज्ञकाः प्रयोक्तव्याः इति कथयति। एवं खलु? नाम व्यवहिताः अपि भवन्ति, नाम साक्षात् धातोः अव्यवहिताः परतः एव गतिसंज्ञकः कश्चन अथवा तत्र उपसर्गसंज्ञकः कश्चन गतिसंज्ञको वा उपसर्गसंज्ञको वा साक्षात् अव्यवहितः एव परतः वा अथवा अव्यवहितः एव प्राग् वा अपेक्षितः इति न भवति। सम्यक् तथा न भवति। ते व्यवहिताः अपि प्रयुज्यन्ते। क्वचित् धातोः परतः किञ्चन पदं भवति, ततः परतः क्वचित् गतिसंज्ञकः वा अथवा उपसर्गसंज्ञकः भवति। एवमेव ततः पूर्वमपि तथैव। ततः पूर्वमपि साक्षात् अव्यवहितः एव गत्युपसर्गसंज्ञकः भवति इत्यपि नास्ति। अव्यवहितः अपि क्वचित् प्रयुज्यते इति भावः। समीचीनम् इति अस्ति अत्र विषयः। सम्यक् इति आम्। तत्र सूत्रस्य अर्थः दृष्टः। व्याख्याता कथयति सूत्रद्वयस्योदाहरणे आह। सूत्रद्वयस्यापि उदाहरणम् अधुना अग्रे कथयति युगपत् इति भावः। किं हरिभ्यामिति आयाहीति प्राप्तम्। तत्र मूले पश्यामः। हरिभ्यां याहि ओक आ त्रिपश्यन्तु। नाम आयाहि इति प्राप्तं, नाम वस्तुतः याहि इति क्रियापदं वर्तते खलु। आ इति च यद् वर्तते यः उपसर्गः सः धातोः प्रागेव भवतु इति ते प्राग्धातोः इत्यनेन प्राप्तं। परन्तु प्रकृते पश्यन्तु, अयम् आ इति उपसर्गः परतः प्रयुज्यमानः वर्तते। तत्रापि व्यवहितः सन् प्रयुज्यमानः वर्तते। मध्ये ओक इति पदेन व्यवधानं वर्तते इति भावः। किं कथयति व्याख्याता? ते प्राग् इत्यत्र संज्ञानियमपक्षः भाष्ये उक्तः। ते इत्यनेन प्रादीन् उपेत्य एतत्पर्यन्तान् स्वरूपेण परामृश्य धातोः प्राक् प्रयुक्तानाम् येषां पूर्वसूत्रैकवाक्यतया संज्ञा विधानात् इति। एवं खलु? भाष्यस्य काचित् चर्चा क्रियमाणा अस्ति। ततः अग्रे नाम एतावत् उक्त्वा पुनः कथयन्नस्ति। अस्मिंश्च पक्षे छन्दसि परेऽपि व्यवहिताश्चेति सूत्रद्वयं च कर्तव्यम्। पक्षान्तरमपि किञ्चन वर्तते, तस्मिन् पक्षे एतत् सूत्रद्वयं न कर्तव्यं। तर्हि तत् पक्षान्तरं किं स्यात् तदर्थं तु अस्माभिः भाष्यमेव सकृत् द्रष्टव्यं भवेत्। तत्र संज्ञानियमः पक्षः कश्चन कृतः वर्तते इति कथयन् अस्ति। तेन नियमेन च किं तत्र उक्तं वर्तते इत्यपि कथितवान्। किं कथितवान् पश्यन्तु। प्रादीन् उपेत्य एतावत् पर्यन्तान् स्वरूपेण परामृश्य धातोः प्राग् नाम प्रादयः इत्यतः आरभ्य इति चिन्तयामः। धातोः प्राक् प्रयुक्तानां येषां पूर्वसूत्रैकवाक्यतया तर्हि पूर्वसूत्रं किं? छन्दसि परेऽपि इति वा अथवा ते प्राक् धातोः संज्ञाविधानात्। संज्ञाविधानकारणात् कश्चन संज्ञानियमपक्षः आश्रितः वर्तते भाष्ये। अतः भाष्ये अत्रत्यः पौर्वापर्यप्रसङ्गः द्रष्टव्यः स्यात्। ततः परमेव पूर्णतया अस्य पक्षस्य इतोपि प्रयोजनं स्वारस्यञ्च अवगतं भवेत्। सम्यक् भवतु।
नागेशेन तु एषा चर्चा कृता नैव दृश्यते। यतः अधः या अपरा व्याख्या अस्ति खलु, नाम मोतिलाल् बनारसिदास् पुस्तके, मोतिलाल् बनारसिदास प्रकाशनसम्बद्धे पुस्तके या अपरा व्याख्या अधः दृश्यते अधुना, सा तत्त्वबोधिनी नास्ति। सः लघुशब्देन्दुशेखरः इत्याख्यः ग्रन्थः वर्तते। सम्यक् भवतु नाम। अग्रे किमुक्तं मूले पश्यन्तु। आमन्द्रैः इन्द्रहरिभिर्याहि। अत्रापि पश्यन्तु, अत्र उपसर्गः आ इति पूर्वं वर्तते, परन्तु व्यवहितः सन् वर्तते। मध्ये मन्द्रैः, इन्द्रः, हरिः, हरिभिः एतावन्ति पदानि मध्ये सन्ति। तैः पदैः तत्र व्यवधानं कृतं वर्तते। अतः आयाहि इति एवं रीत्या अत्र अवगन्तव्यं भवति। सम्यक्। अतः वेदे अन्यत्रापि उपसर्गाः धातोः प्राक् अपि च परतः अपि भवितुम् अर्हन्ति। किञ्च तत्र नाम पूर्वं परमपि भवितुम् अर्हति, पूर्वमपि भवितुम् अर्हन्ति, व्यवहिताः अपि भवितुम् अर्हन्ति, अव्यवहिताः अपि भवितुम् अर्हन्ति। वस्तुतः अव्यवहितत्वस्य तु अत्र उदाहरणं न दत्तं, तत्तु प्रसिद्धं, पूर्वत्वे तु प्रसिद्धतया द्रष्टुं शक्यन्ते, परन्तु परत्वे अव्यवहितत्वेन उदाहरणमपि द्रष्टव्यं। तदर्थं वेदः एव साक्षात् द्रष्टव्यः भवति। सम्यक्। ततः अधुना अग्रे पश्यामः। अग्रे सूत्रं पठ्यमानं वर्तते। व्याख्याता इङ्गितं करोति इन्धि। मूले पश्यामश्चेत् इन्धि भवतिभ्यां च इति दृश्यते सूत्रम्। एवं खलु? तत्र इन्धि भवतिभ्याम् इति एतत्तु अयं पुनः द्वितीयपादं प्रविष्टवान्। तर्हि पादेषु क्रमः नाश्रितः वर्तते तेन इति भाति अत्रत्यं स्थलं दृष्ट्वा। पूर्वं छन्दसि पुनर्वस्वोरेकवचनम् इत्यत्र प्रथमाध्यायस्य द्वितीयपादस्य चर्चां कृतवान्, ततः चतुर्थपादं प्रति प्रविष्टः। अधुना इन्धि भवतिभ्यां च इति द्वितीयस्य पादस्य आरम्भे एव पुनः चर्चाम् आरब्धवान् अस्ति। अतः प्रकृते वैदिकप्रक्रियायाम् अध्यायक्रमः तु आश्रितः, पादक्रमः सूत्रक्रमो वा यथावन्नाश्रितः इति भाति। तत्र विषयसम्बन्धभेदकारणात् इति अहं वक्तुं शक्नोमि अथवा इति चिन्तयामि। अस्तु, भवतु नाम। इन्धि भवतिभ्याम् इति पञ्चमीविभक्तेः द्विवचनान्तं भवति, च इति प्रथमान्तं भवति। इन्धिश्च भवतिश्च, इन्धि भवति ताभ्याम्, इन्धि भवतिभ्यां। प्रकृते असंयोगाल् लिटिगितु इत्यतः तत्र लिट् अपि च कित् इत्येतद्द्वयम् अनुवर्तते। व्याख्याता कथयति इन्धिदीप्तौ, ततः अपि पूर्वं लिट् किदिति, न ततः पूर्वं किं कथयति, इन्धित्युच्चारणार्थेन इकारेण निर्देशः। उच्चारणार्थकः इकारः वर्तते। सुट्तिथोः इतिवत् न तु इक्स्तिपौ इति इका, इका अत्र निर्देशः न कृतः वर्तते। कुतः? नलोपापत्तेः। सुट्तिथोः इतिवत् तत्र ति इत्येतस्य इका निर्देशः कृतः वर्तते खलु। सुट्तिथोः तकारे थकारे च परतः इति वा, अथवा ति इति अपि च थ इति च परतः इतिवत्
न तु इक्ष्तिपौ नैव तथा न किं कथयति इन्धीत्युच्चारणार्थेन इकारेण निर्देशः कृतः सुट्थितोः इतिवत् तदनन्तरम् अर्धविरामः स्थापनीयः सुट्थितोः इतिवत् नाम तत्र इकारः तत्र उच्चारणार्थकः कृतः वर्तते उच्चारणे क्लेशः यथा न स्यात् कथयति न तु इक्ष्तिपौ धातुनिर्देशे इति इका नाम इकानिर्देशः नावगन्तव्यः न लोपापत्तेः तथा चेत् प्रकृते न लोपस्य आपत्तिः स्यात् केन परन्तु तत्तु एवं सत्यं नाम न लोपापत्तिः चेत् प्रकटनीया तर्हि तु अनिदितां हलोपधायाः क्ङिति इत्यनेन खलु वक्तव्यं वा न वा परन्तु इका यदि धातुः निर्दिष्टः भवति तदा तत्र न लोपः न शङ्क्यते खलु न लोपः तु इदित् यदि धातुः न भवति तदा न लोपः प्राप्तः भवति खलु प्रकृते तु इन्धी भवतिभ्यां च इत्यत्र इन्धी इति धातुः खलु भवति स तु ईदित् वर्तते अतः न लोपः अत्र तत्र प्रसङ्गे अनिदितां हलोपधायाः क्ङिति इत्युच्यते खलु नाम अनिदितां सः अनिदित् भवेत् धातुः अनिदित् तु एषः धातुः अस्ति एव न वा अतः व्याख्यातुः इक्ष्तिपौ इति इका तु अयं न निर्दिष्टः वर्तते अन्यथा न लोपापत्तेन न लोपस्य आपत्तिः स्यात् इति कं लक्ष्यं पुरस्कृत्य उक्तवान् इति व्याख्यातुः अस्याम् एतां पङ्क्तिमादाय इतोपि अत्र चिन्तनम् अपेक्षितं भवति सम्यक् नाम मम काचित् विप्रतिपत्तिः वर्तते तावदेव नाम इक्ष्तिपौ इति इका निर्दिष्टे सति न लोपापत्तिः कथं यतः न लोपः यदि तदेव नाम सत्यम् इका निर्दिश्येत यदि तर्हि इन्ध इक च कित् सत्यं सम्यक् वदन् अस्ति अधुना मया अवगतम् इक कित् वर्तते नाम यः प्रयोगः कृतः वर्तते मूले सूत्रे कः इन्धि इति तर्हि तत्र नकारस्य लोपः स्यात् इक् इति कित् प्रत्यये परतः अनिदितां हलोपधायाः इति यतः अनिदितेव अस्ति खलु अयं धातुः अतः इन्धि भवतिभ्यां च इति न वक्तव्यम् इधि भवतिभ्यां च इति खलु उच्येत इति अतः सत्यम् अधुना सम्यक् अयम् उच्चारणार्थकः एव इकारः वर्तते इकानिर्दिष्टः अयं धातुः नास्ति इति भावः इति अत्र स्पष्टता कर्तव्या अस्तु अग्रे कथयति असंयोगा लिट् कित् इत्यतः लिट् कित् इत्यनुवर्तते ताः लिट् कित् इति मूले पश्यन्तु आभ्यां परः अपि लिट् कित् स्यात् सम्यक् एताभ्यां धातुभ्यां परतः अपित् लिट् यः वर्तते पित् लिट् कः भवति अपित् लिट् च कः भवति इति वयं जानीमः सः कित् स्यात् नाम कित्वादिदेशः अयं वर्तते कथयति इन्धी दीप्तौ लिटः कित्वात् अनिदिताम् इति न लोपः लिटः कित्वात् न लोपः प्रवर्तते संयोगात् परत्वात् पूर्वेण अप्राप्तौ वचनं केन संयोगात् लिट् कित् इति एवं खलु अतः तत्र किमुदाह्रियते समीधे दस्युहन्तमम् इति समीधे इति प्रयोगः तत्र ज्ञातव्यः इति अहं चिन्तयामि तत्र ईधे इति प्रयोगः वस्तुतः एवं खलु तत्र इन्धी इति धातु इन्ध इति अवशिष्यते लिट् प्रत्ययः भवति तस्य स्थाने तिप् इति प्रत्यय आदेशः भवति पुनः लिटस्तजयोरेषरेचितेन तस्य स्थाने एष इति भवति तत्र इन्ध ए इति भवति धातोः द्वित्वं भवति हलादिशेषः इ इन्ध ए इन्धि भवतिभ्यां चित्तेन कित्वं भवति इति कृत्वा अनिदितां हलोपधायाः इत्यनेन नकारस्य लोपः भवति इ इध ए
सवर्णदीर्घः भवति अकस्सवर्णे दीर्घः इत्यनेन ईधे इति भवति। समिति उपसर्गः यदि योज्यते तर्हि समीधे इति प्रयोगः सिद्धः भवति। तर्हि प्रकृते असंयोगाल् इत्यनेन कित्वमेव न भवति स्म। तस्मात् कारणात् प्रकृते तत्र तन्नाम न लोपः अपि न भवति स्म। एतदर्थमिदं सूत्रम् उक्तम् इति भावः। पुत्र ईधे अथर्वणः इत्यस्ति। दस्युहन्तमं समीधे दस्युहन्तमम् इति वेदवाक्ये समीधे इति रूपं साधितं। द्वितीयम् उदाहरणम् ईधे इत्यस्यैव पुत्र ईधे अथर्वणः। सम्यक्। अग्रे कथयति किम् इन्दि भवतिभ्यां च भूधातोः अपि ग्रहणं कृतं खलु। कथयति बभूव मूले किम् उक्तवान् इदं व्याख्यातम् इदं प्रत्याख्यातं व्याख्यातम् इति न प्रत्याख्यातम् अस्तु बभूव। पश्यन्तु कित्वात् वृद्धिभावे बभूव इत्यत्र पश्यन्तु कित्वात् वृद्धिभावे भुवो बुग्मुङ्लिटोः इति बुक्। अत्र पित्वात् पूर्वेण अप्राप्तौ वचनं। सम्यक्। तर्हि पूर्वेण प्रकृते प्राप्तिः नास्ति कस्य कित्वस्य। अतः अप्राप्तौ इदं वचनम् अत्र आरभ्यते। तर्हि धातुः कः भवति अर्थात् भू इति धातुरेव खलु। अतः प्रत्याख्यानं नाम भाष्ये एतस्य सूत्रस्य अपेक्षैव नास्ति। तदेव कथयति व्याख्याता कित्वात् वृद्धिः नैव इदमिति इन्धीति सूत्रं नाम इन्धि भवति भ्याञ्ज इति सूत्रं भाष्ये प्रत्याख्यातं वर्तते। प्रत्याख्यानचर्चा मूले अपि नास्ति अत्रापि नास्ति। परन्तु नाम इन्धि तत्र ईधे इति रूपं प्रकारान्तरेण साधयितुं शक्यते। बभूव इति तु अस्माभिः साधितमेव अस्ति पूर्वमपि। अतः प्रकृते अस्य सूत्रस्य अपेक्षैव नास्ति इति भाष्यकारेण प्रत्याख्यानम् अस्य सूत्रस्य कृतं वर्तते। प्रत्याख्यानचर्चा इतोपि विस्तरेण द्रष्टव्या चेत् अस्माभिः महाभाष्यग्रन्थः एव द्रष्टव्यः। सम्यक् भवतु। अत्र अधुना अग्रे इतोपि विशेषः कश्चन उच्यमानः वर्तते। प्रत्याख्यानविषयः एव उच्यमानः अस्ति। सत्यं सत्यं। कथं किं प्रत्याख्यानमिति उच्यमानम् अस्ति। छन्दोविषयत्वात् इति मूले पश्यन्तु इन्धेश्छन्दोविषयत्वात् भुवः वुकः नित्यत्वात् ताभ्यां लिटः किद्वचन अनर्थक्यम् इति भाष्ये अस्य प्रत्याख्यानं कृतं वर्तते। अस्तु तर्हि तद् भाष्यमपि भाष्यस्थविचारः अपि अत्र उच्यमानः वर्तते। अस्तु व्याख्याता कथयति अयमभिप्रायः इन्धेर्भाषायाम् इजादेश्च इत्यामा भाव्यम्। इजादेश्च गुणतो नृच्छा इति आं भवेत् एवं खलु। इन्धाञ्चकार इति किमपि भवेत्। छन्दसि तु अमन्त्रे इति प्रतिषेधात् कास् प्रत्ययादाममन्त्रे लिटि अमन्त्रे इति यद्यप्यां नास्ति तथापि छन्दस्युभयथा इति लिटः सार्वधातुकत्वे ङित्वात् समीधे इति न लोपः। श्नमभावस्त्वार्धधातुकत्वात् छन्दसि दृष्टानुविधानात्। सम्यक्। अतः नाम प्रकारान्तरेणापि समीधे इति प्रयोगः सिद्ध्यत्येव इन्धेश्छन्दोविषयत्वात् इत्युक्तत्वात्। तत् कथं कथं भवति तद् व्याख्यात्रा उक्तमेव। अपि च बभूव इत्यत्र कथयति वुको नित्यत्वात् इति मूले पश्यन्तु वुको नित्यत्वात् ताभ्यां लिटः किद्वचन अनर्थक्यम् इति भाष्यवार्तिकमेव अत्र पठितं वर्तते। कथयति परनित्यान्तरङ्गापवादानाम् उत्तरोत्तरं बलीयः इति परिभाषया परान्नित्यस्य बलीयस्त्वात् कृताकृतप्रसङ्गित्वेन नित्यत्वात् इति वैदिकीप्रकरणे प्रथमोऽध्यायः। वैदिक्याः प्रक्रियायाः प्रकरणमिदं वैदिकीप्रकरणं। प्रथमोऽध्यायः सम्पन्नः। अतः इन्धि भवतिभ्याञ्च इति सूत्रं नैव कार्यम् इति तत्र उक्तं वर्तते। एवञ्च वैदिकप्रक्रियायाम् अस्माकं क्रमे प्रथमस्य अध्यायस्य अयं द्वितीयः अन्तिमश्च पाठः सम्पन्नः। सम्यक्। अग्रिमम् अध्यायं पुरस्कृत्य तत्रत्यम् अग्रिमं च सूत्रं सूत्राणि पुरस्कृत्य वयम् अग्रिमे पाठे उपस्थिताः भविष्यामः।
अद्यतनपाठः अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। श्रौत्रारहन्ति जनिर्मुन्यैर्महर्षिभिरहर्दिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयते तराः। एवञ्च तदेव अग्रिमे पाठे पुनः मिलामः। नमो नमः।